मवृष्णियम् भवावाजस्य सङ्गधे सद्यो जातम् प्रपद्यमि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भव स्व माम् भवोद्भवाय नमः श्रीगङ्गापार्वतीसमेतरामलिङ्गेश्वरस्वामिनेन महाक्षीरेण स्नपयामि अधिक्रावणो अकारिषण्ष्णोरश्वस्य वाजिनः पुरभिनो मुखाकरत्प्रण आयुगुंषितारिष तु వామదేవాయ నమో జ్యేష్టాయ నమ శ్రేష్టాయ నమో రుద్రాయ కాలాయ నకాయన వికరణాయ నమో బలవికరణాయ నమ బయ నమ బల ప్రమనాయ నమూతమనాయ నమో మనోన్మనాయ నమ श्रीगङ्गापर्वतीसमेतरामलिङ्गेश्वरस्वामिनी नमः दध्ना स्नपयामि शुक्रमसि ज्योतिरसि तेजोऽसि देववः सितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अघोरेभ्यो त्रिघोरेभ्यो घोरघोरदरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः इति आज्येन स्नापयामि वा ओम न वा मधुवातायते मधु क्षर दि सिंधव मध्वीर्न सतोषधी मधु नक्त मुतोषसी मधुम्त्थि गुंरज मधु दौरस्त नीता अस्तु ननस्पतिमधु मस्त सूर्य मध्वीर्गा वो बवंपुषा विमहे महादेवाय धीमह अन्नाद्र प्रचोदया तो मधुनामी पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहरी तु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाङ्गदाभ्यः इति शर्करया स्नपयामि ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम्

भूरस्य निषङ्गकिः ते वृक्षाणाम् पदयेन नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पदये नमो नमः उच्चैर्घोषाया क्रन्दयते पत्नीनाम् पदयेन नमो नमः कृत्स्न धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्या भद्रम् पश्येवाक्षभीर्यजत्राः स्थिरैरङ्गैस्तुष्टु वा गुंसस्तनूभिः यशेमदेव हितदायुः स्वस्ति न इन्द्रवृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम् शान्तिः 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 ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे हते करोमि ओं शाम् दिश्याम् दिश्यान्तिः दिश्यान ॐरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिरमानुषेब्देः शञ्चतुष्पदे ओम् शाम् दिश्यान्तिः दिश्यान,